अधुना द्रष्टुं शक्नुवन्ति सर्वे? सम्यक् अस्ति गुरुमाता, सम्यक् अस्ति, बहु सम्यक् अस्ति। बहु सम्यक् अस्ति अधुना। सर्वे द्रष्टुं शक्नुवन्ति? आम्, सम्यक् रूपेण दृश्यते। अधुना अकारान्त पुल्लिंग समानरूपं भवति अकारान्त नपुंसकलिङ्गमपि। वाहनं वाहने वाहनानि वाहनं वाहने वाहनम्। अनन्तरं तृतीया विभक्तौ किं भवति? वाहनेन वाहनाभ्यां वाहनाभिः वाहनैः वाहनैः वृक्षैः बालकैः तैः। अवगतम्? धनिकजनाः किं कुर्वन्ति? वाहनैः यात्रां कुर्वन्ति। धनिकजनाः किं कुर्वन्ति? वाहनैः। धनिकजनाः वाहनैः यात्रां कुर्वन्ति। बहूनि वाहनानि सन्ति तेषां समीपे। वाहनैः एकवारं, कार्यानेन एकवारं, विमानयानेन एकवारं, धूम्रयानेन बहूनि वाहनानि सन्ति। वयमपि जनाः वाहनैः यात्रां कुर्वन्ति। जनैः कैः यात्रां कुर्वन्ति? जनैः वाहनैः यात्रां कुर्वन्ति। यात्रां कुर्वन्ति। वाहनैः, वाहनं वाहनैः। सौचिकः सीवनयन्त्रेण सीव्यति। सौचिकः कंचुलिका अस्ति, कंचुलिकां सीवनयन्त्रेण सीव्यति। सौचिकः केन सीव्यते? सौचिकः सीवनयन्त्रेण सीव्यति। कुञ्चिका अस्ति, अत्र पश्यन्तु। कुञ्चिका तालस्य कुञ्चिका अस्ति। कुञ्चिका अनुराध तालस्य कुञ्चिका अस्ति। कुञ्चिका जानन्ति सर्वे? कुञ्चिकया तालम् उद्घाटयति। तालमपि आनयति। कुञ्चिकाभ्यां कुञ्चिकाभिः कुञ्चिकया कुञ्चिका अस्ति, अत्र पश्यन्तु। कुञ्चिका तालः। कुञ्चिकया अहं कुञ्चिकया उद्घाटयामि। తాళమని ఏమంటారండి? తాళహ కుञ्चिका। कुञ्चिकया तालम् उद्घाटयामि। द्विवचने किं भवति? कुञ्चिका द्विवचने कुञ्चिकाभिः। बहुवचने किं भवति? कुञ्चिकाभिः। तालान् उद्घाटयामः। वयं कुञ्चिकाभिः तालान् उद्घाटयामः। अवगतम्?
अवगतं अवगतं न अवगतम्? अवगतं माता कुञ्चिकाभिः आळम् उद्घाटय। शाकापणिकः, शाक आपणिकः भवति, शाकं विक्रीणाति, यः शाकं विक्रीणाति सः शाक आपणिकः। शाक आपणिकः शाकापणिकः सन्धि। शाकापणिकः तुला अस्ति, तुला अस्ति, शाकापणिकः किं करोति? तुला तोलया तोलनं करोति। तोलयति तुलाभ्यां तोलयति शाकापणिकौ शाकापणिकौ तुलाभ्यां तुलाभ्यां तोलयति तोलयतः तोलयतः बहुवचने शाकापणिकाः तुलाभ्यां तुलाभिः कः उक्तवान्? तुला है ना, तुलः नास्ति, तुला अस्ति, तुला तुलैः भवति, तुलाभिः भवति, तुलाभिः तोले सेक आपणी तोलयन्ति, तोलयतः तोलयन्ति, एकः तोलयति, आपणिकः तोलयति, आपणिकौ तोलयतः, आपणिकाः तोलयन्ति। एकः बहूनां प्रयोगं न करोति, एकस्य एव प्रयोगं करोति। एक आपणिकः कति तोलानां प्रयोगं करोति सः? एकतुला वदन्तु एकवारम्। एक आपणिकः तुलया तोलयति। यदि द्वौ आपणिकः सन्ति, आपणिकः तुलाभ्यां तोलयतः आपणिकाः तुलाभिः तुलैः करेक्ट तुलाभिः कः वदति? तुलैः कः वदति? वदतु प्रथमं। तुलैः न, एकवारं शृण्वन्तु। तुला अस्ति, तुलः अस्ति, तुलः न तुलः, तुला तुलः। यदि तुलः अस्ति तुलैः भवति, तुला अस्ति, तुलाभिः, द्विचक्रिका द्विचक्राभिः, छुरिका छुरिकाभिः, कुञ्चिका कुञ्चिकाभिः। अत्र बहुवचने भिः भवति, आभिः, आभ्यां भिः, किं भवति? याभ्यां भिः। पुनरेकवारम् अहं वदतु। लक्ष्मणराव महोदय अन्य अस्ति? लक्ष्मणार्य अस्ति अद्य? नास्ति? अस्ति माताजि। अहं वदामि। अहं द्विचक्रिकया गच्छामि, आवां द्विचक्रिकाभ्यां गच्छामः, वयं द्विचक्रिकाभिः गच्छामः। त्वं प्रयोगं कुर्वन्तु। अत्र त्वं प्रयोगं। त्वं द्विचक्रिकया गच्छसि। उत्तमम्। अहं द्विचक्रिकया गच्छामि, युवां द्विचक्रिकाभिः युवां विवचनं
द्विचक्रिकाभिः द्विचक्रिकाभ्यां एकवारं ध्यानेन शृण्वन्तु आकारान्त स्त्रीलिङ्गेषु किं भवति तृतीया विभक्तौ या एकवचने या द्विवचने भ्यां बहुवचने भिः या भ्यां भिः या भ्यां भिः तृतीया विभक्तौ रूपं परिवर्तनं भवति न भवति? परिवर्तनं भवति। भवति। अस्तु आकारान्त स्त्रीलिङ्गशब्दानां कृते एव आ किं भवति विसर्ग ह्रस्वः भवति लता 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 लत भवति छुरिका छुरिक भवति छुरिका छुरिका छुरिकया द्विचक्रिका द्विचक्रिकया अग्निपेटिका अग्निपेटिकया या दीर्घं भवति प्रथमाक्षरं ह्रस्वः भवति अनन्तरं भ्यां भ्यां संयोजनं कुर्वन्तु लता लताभ्यां द्विवचने किं भवति लता लताभ्यां छुरिका छुरिकाभ्याम् अग्निपेटिका अग्निपेटिकाभ्यां तुला तुलाभ्यां छुरिका छुरिकाभ्यां मापिका मापिकाभ्याम् अनन्तरं बहुवचने बालिकाभिः छुरिकाभिः तुलाभिः अवगतं नावगतम् अधुना अवगतं माताजि या एकवारं शृणु या भ्यां भिः या भ्यां भिः अकारान्त पुल्लिङ्गे किं भवति एन आभ्याम् ऐः एन आभ्याम् ऐः बालकः बालकेन बालक एन बालकेन बालक आभ्यां बालकाभ्यां बालकैः बालक ऐः बालकैः अकारान्त पुल्लिङ्गे येन आभ्याम् ऐः आकारान्त स्त्रीलिङ्गे चित्रं दृष्ट्वा यदि वदन्ति बहु समीचीनं भवति। अस्तु कन्दुकमस्ति कन्दुकं जानन्ति सर्वे न जानन्ति? जानन्ति माताजि कन्दुकं जानन्ति न जानन्ति? जानन्ति बाल् पुरातन छात्राः जानन्ति कन्दुकम् अकारान्तर पुंसकलिङ्गं कङ्कणं कङ्गतं बालकः कन्दुकेन क्रीडति केन क्रीडति कन्दुकेन क्रीडति बालकः कन्दुकेन क्रीडति कन्दुकं तृतीया विभक्तौ द्विवचने किं भवति कन्दुकाभ्यां कन्दुकाभ्यां बहुवचने कन्दुकैः अकारान्त पुल्लिङ्गवत् भवन्ति नपुंसकलिङ्गरूपाणि अकारान्त पुल्लिङ्गवत् बालकेन बालकाभ्यां बालकैः वृक्षेण वृक्षाभ्यां वृक्षैः सूर्येण सूर्याभ्यां सूर्यैः एतादृशं कन्दुकेन कन्दुकाभ्यां कन्दुकैः समानरूपं भवति अकारान्त पुल्लिङ्गं समानरूपं भवति अकारान्त पुल्लिङ्गस्य अकारान्त नपुंसकलिङ्गस्य समरूपम् अस्ति अवगतं न अवगतम् द्विवचने समानमस्ति
अकारांत पुल्लिंगम अकारांत नपुंसकलिंगम अकारांत पुल्लिंगम अकारांत नपुंसकलिंगम समान आकारांत आकारांत स्त्रीलिंगम भिन्न आकारांत स्त्रीलिंगम भिन्न अधुना अहं वदामि स्त्रीलिंगमस्ति पुल्लिंगमस्ति भवन्तः वदन्तु तुलाभिः आपणिकाः तुलाभिः तोलनं कुर्वन्ति अत्र तुलाभिः आकारान्त स्त्रीलिंगमस्ति अकारान्त पुल्लिंगमस्ति अकारान्त नपुंसकलिंगमस्ति वदन्तु नपुंसकलिंगम आकारान्त स्त्रीलिंगम आकारान्त स्त्रीलिंगम नपुंसकलिंगम का वदति तुलाभिः तुलाभिः भिः यत्र भिः वदति तत्र स्त्रीलिंगमेव आकारान्त स्त्रीलिंगम् अत्र पाठं कविभिः अत्र अकार ईकारान्त पुल्लिङ्गे अपि भवति भिः व्याकरणं पठामः तदा सम्यक् अवगतं भवति अधुना यत् पाठयामि तदेव पठन्तु सर्वे छुरिका अस्ति छुरिका छुरिका स्त्रीलिङ्गशब्दः पुल्लिङ्गशब्दः नपुंसकलिङ्गशब्दः बहुवचने किं भवति बहुवचने किं भवति छुरिकाभिः छुरिकाभिः उत्तमम् उत्तमं रोटिका रोटिका स्त्रीलिंग द्विवचने किं भवति द्विवचने किं भवति रोटिकाभ्यां रोटिकाभ्याम् अत्र नासिका अस्ति नासिका नासिका आकारान्त स्त्रीलिङ्गशब्दः आकारान्त स्त्रीलिङ्गशब्दः द्विवचने किं भवति नासिकाभ्यां बहुवचने नासिकाभिः उत्तमम् उत्तमम् पञ्च हस्तः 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 अकारान्त पुंलिङ्गशब्दः बहुवचने किं भवति हस्तौ हस्ताः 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 भवति तृतीया विभक्तिः हस्तैः एकः वदति हस्ताः वदन्ति हस्तैः वदन्ति एकः वदति तृतीया विभक्ति बहुवचने हस्तैः उत्तमं द्विवचने किं भवति हस्ताभ्यां नेत्रं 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 वदतु अकारान्त पुल्लिङ्गमस्ति नपुंसकलिङ्गमस्ति आकारान्तमस्ति किमस्ति नेत्रं नपुंसकलिङ्गं द्विवचने द्विवचने नेत्राभ्यां नेत्रेण द्विवचने नेत्राभ्यां एकवचने द्विवचने द्विवचने नेत्राभ्यां बहुवचने बहुवचने तृतीया विभक्ति नेत्रैः वयं नेत्रैः द्रष्टुं शक्नुमः वयं नेत्रैः द्रष्टुं शक्नुमः वयं शक्नुमः शक्नुमः नेत्रैः सन्ति नेत्राणि सन्ति सर्वे नेत्राणि न सन्ति नेत्राणि सन्ति एकः नेत्रैः नेत्राभिः नेत्राणि न सन्ति वयं सर्वे नेत्रैः वयं सर्वे नेत्रैः नेत्राणि सन्ति अस्माकं नेत्राणि सन्ति न सन्ति दशकण्ठः रावणः द्रष्टुं शक्नोति सः दशकण्ठः कति 20 नेत्राणि
विंशति नेत्राणि सन्ति नेत्राणि। नेत्रैः द्रष्टुं शक्नोति वयं न शक्नुमः वयं श्रोत्रम् अपि नेत्राभ्यां वक्तुं शक्नुमः श्रोत्रम् अस्ति श्रोत्रम् वयं कर्णः नेत्राभ्यां अपि वक्तुं शक्नुमः कर्णः अत्र पश्यन्तु कर्णः अकारान्त पुल्लिङ्गं श्रोत्रम् अकारान्त नपुंसकलिङ्गम् ओम श्रोत्रं श्रोत्रं वदन्ति पठनं कुर्वन्ति श्रोत्रं श्रोत्रे श्रोत्रं तृतीया विभक्तौ किं भवति श्रोत्राभ्यां द्वयोः कृते एकस्य कृते श्रोत्राभ्यैः श्रोत्रेण येन श्रोत्रेण श्रोत्रेण शृणोमि श्रोत्राभ्यां श्रोत्राभिः न शक्नोति श्रोत्राभिः न भवति श्रोत्रैः भवति श्रोत्रैः श्रोत्रम् अकारान्त नपुंसकलिङ्गं श्रोत्रम् अकारान्त नपुंसकलिङ्गम् अहं श्रोत्राभ्यां श्रोत्रं श्रोत्रेण श्रोत्राभ्यां श्रोत्रैः श्रोत्रेण दानेन पाणिर्नतु कङ्कणेन श्लोकमस्ति नास्ति दानेन पाणिर्नतु कङ्कणेन अन्य श्लोकमस्ति अद्भिर्गात्राणि शुध्यन्ति गात्रं शरीरम् अद्भिर्गात्राणि शुध्यन्ति शरीराणि कथं शुध्यन्ति जलेन तृतीया बहुवचनम् अद्भिः गात्राणि शुध्यन्ति मनः सत्येन तृतीया एकवचनं सत्येन शुध्यति विद्या तपोभ्यां भूतात्मा बुद्धिः विद्या च तपश्च विद्या तपोभ्यां भूतात्मा बुद्धिर्ज्ञानेन शुध्यति अत्र तृतीया विभक्ति बहुवारम् आगतं न आगतम् आगतं तृतीया विभक्ति बहुवारं संपूर्ण श्लोकं तृतीया विभक्तेः उपरि अस्ति संपूर्ण श्लोकं कस्य उपरि अस्ति कस्मिन् उपरि द्वितीया विभक्ति कस्मिन् उपरि तृतीया विभक्तेः उपरि अद्भिः गात्राणि शुध्यन्ति अद्भिः एक बहुवचनमस्ति अद्भिः गात्राणि बहुवचनं गात्राणि शरीराणि सत्येन विद्या तपोभ्यां ज्ञानेन तृतीया विभक्ति भवति न भवति अस्मिन् श्लोके तृतीया विभक्ति भवति न भवति यदि वयं तृतीया विभक्ति सम्यक् जानीमः तदा बहु आनन्दम् अनुभवं कुर्मः सत्यमस्ति असत्यं सत्यमस्ति सत्यम् अधुना अहं क्रियारूपं पाठयामि आज्ञा अस्ति पठति स्वयं क्रिया करोति अत्र आज्ञां ददाति आचार्यः अन्यः पठतु पठतां पठन्तु हे बालक पठतु लक्ष्मणराव महोदय पठतु द्वौ पठतां वेंकटेश महोदय लक्ष्मणराव महोदय पठतां सर्वे पठन्तु त्वं पठ युवां पठत्
त्वं पठतं पठतम् यूयं पठता यूयं पठता अहं पठामि आवां पठावा वयं पठामः पठ एकवारम् अहं वदामि एकवारं सर्वे वदन्तु पठतु पठतु पठतां पठतां पठन्तु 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 पठ पठ पठतं पठतं पठता पठत पठामि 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 ಅಂದ್ರೆ ಸರಿ ಪಠಾಮಿ भावा पठामि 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 पठाव पठाव पठाम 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 अत्र लिख लिखतु लिखतु लिखतां लिखतां लिखन्तु लिखन्तु लिख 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 ಲಿಖ लिखतं लिखतं लिखत लिखता लिखामि लिखानि लिखाव ಲಿಖಾವ लिखाम अत्र पश्यन्तु एकवारं तु ताम् अन्तु तु ताम् अन्तु ಅಂತು तं ತಾಂ पठ अपठ तं त तं त आनि आवा आम् आनि आवा आम् सरलरूपं तत्र संयोज्य वयं वक्तुं शक्नुमः खाद खाद वदन्तु खादतु खादतु ಖಾದತಾಂ खादतु खादतां खादतु खादन्तु खाद ಖಾದ खाद खादतं खादतं खादत खादत खादामि खादामि खादाव खादाव खादाम खादाम पिब पिब पिबतु पिबतु पिबतां पिबतां पिबन्तु पिबन्तु पिब पिब पिबतं पिबतं पिबत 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 पिबानि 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 पिबाम पिबाव पिबाम पिबाम क्रीडतु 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 क्रीडतां क्रीडतां क्रीडन्तु क्रीडन्तु क्रीड क्रीड क्रीडतं क्रीडतं क्रीडत क्रीडत क्रीडानि क्रीडानि क्रीडाव क्रीडाव क्रीडाम क्रीडाम पश्यतु पश्यतु पश्यतां पश्यन्तु पश्यन्तु पश्य पश्य पश्यतं पश्यतं पश्यत पश्यत पश्यत् पश्यत पश्यतं पश्यानि पश्याव याव पश्याम पश्याम याम लक्ष्मणराव महोदय वेङ्कटेशं महोदय पृच्छतु वदतु खादतु इति मध्यमपुरुषप्रयोगं कृत्वा त्वं खाद एतादृशप्रयोगं कृत्वा वदतु त्वं पठ त्वं खाद कापत् त्वं खाद खाद युवां खादतं याम खादतं यूयं खादत ययों खादत अहं खाद शिवप्रसाद महोदय अस्ति आचार्य महोदय अस्ति अस्मि अस्मि माताजी अस्तु भवान् वदतु अत्र अहं చెప్పండి अहं खादामि अहं खादानि खादामि यं खादावा खादामि अत्र
नि अन्यं पृच्छामः अहं खादामि अहं पठामि अहं खादामि अत्र अहं खादामि अहं खादामि खादानि నీ తప్పండి మీ అండి ద్వయం करेक्ट नि नी खादामि ना नि खादामि खादानि द्वयं खादावा द्वयम् आवाम आवा अहम् आवां वयम् वयम अहं खादानि आवा खादावा अवां खादावा సాదా अहं खादाम् अवां खादाम् अहं खादाम् वयम वयम खादाम् का वदति गंगा पार्वती भगिनी वदति चन्दना वदति का वदति अहं वदामि खाद शब्दप्रयोगम् अहं अहं खादामि आवां खादावा वयं खादाम अस्तु बहु उत्तमम् अत्र सः प्रयोगं कृत्वा पश्यतु सः पश्यतु बालकस्य प्रयोगं बालकः पश्यतु 2 నిమిషాల పైకి అబ్బారు అయిపోయింది అంతలోకి ఇది బాలకౌ పశ్యతాం బాలకాः పఠन्तు పశ్యంతు अत्र कल्याणी भगिनी भगिनी पश्यतु भगिनी पश्यतु भगिन्यौ पश्यतां भगिन्यः पश्यन्तु एतादृशं वदन्तु क्रीड क्रीड क्रीडं भगिनी भगिन्यौ भगिन्यः भगिनी क्रीडतु भगिन्यौ क्रीडतां भगिन्याः क्रीडन्तु माता अत्र कः का सन्ति राघव महोदय भवान् नाम वदतु अहं पृच्छामि प्रश्नं माताजि अहं पठति पठतु भवानेव वदतु किं पुत्रः भवतः पुत्रस्य नाम किमस्ति हरिः हरिः पठतु हरे पठतां हरिः हरौ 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 पठतु हरे पठन्तु हरयः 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 पठन्तु उत्तमम् हरे पठतु हरे पठतु कवि कविः कवौ कवयः कवि पठतु कवौ पठतां कवः पठतु अहम् एकवारं पश्यामि कवौ अस्ति कवि एकवारं पश्यामि तत्र महोदयः महोदयः वदतु महोदयम् उक्त्वा महोदयः पठतु महोदयौ पठतां महोदयाः पठन्तु महोदयः वदतु महोदयः पठतु महोदयौ पठतां महोदयाः पठन्तु अवगतं सम्यक् श्वः पुनः पृच्छामि अहं चतुर्भिः प्रकारैः विद्या भवति सर्वे विद्यार्थिनः सन्ति अतः आदेशं पालनं कुर्वन्तु अवगतं न अवगतम् अवगतं माताजि सर्वे कुर्वन्ति न कुर्वन्ति अत्र किञ्चित् रूपं पृथक् अस्ति करोतु क्रियाणां
कनादिने अस्ति करोतु एकवारं वदन्तु करोतु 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 सम्यक् सम्यक् द्रष्टुं शक्नुवन्ति न दृष्णु सम्यक् माताजि सम्यक् करोतु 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 कुरुतां कुरुतां कुर्वन्तु कुर्वन्तु बहुवारं वयं वदामः आचार्य महोदयः वदति अहं सर्वे शृण्वन्तु सर्वे कुर्वन्तु कुर्वन्तु इति बहुवारं श्रुतवन्तः सर्वे कुरु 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 कुरुतं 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 कुरुता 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 कुरवाणि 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 कुरवाव कुरवाव कुरवाम कुरवाम माताजी करवाम करवाणी माताजी क्षम्यतां करवाणि करवाणि करवाव करवाम करवाम सम्यक् लक्ष्मणराव महोदय धन्यवादः अत्र महोदयः करोतु महोदयः करोतु महोदयौ कुरुतां महोदयाः कुर्वन्तु महोदयाः कुर्वन्तु त्वं कुरु युवां कुरुतं यूयं कुरुता अहं करवाणि करवाम वयं करवाम करवाम पृथक् अस्ति दश गणाः सन्ति धातुपाठे दश गणाः सन्ति पृथक् पृथक् किञ्चित् परिवर्तनं भवति प्रक्षालयति चोरयति चुरादिगणम् अस्ति अस्ति एतादृशम् अदादिगणम् अस्ति पृथक् पृथक् भवति यदि सम्पूर्ण संस्कृतं पठितुम् इच्छन्ति तेषां कृते पुनः वदामः किञ्चित् किञ्चित् यदा अतिथिरूपेण आगच्छन्ति किञ्चित् फलाहारं किञ्चित् अल्पाहारं दत्वा प्रेषयिष्यामः एतादृशमस्ति भवन्तः अस्माकम् अस्तु मम पाठः अद्य अत्रैव अलम् गीतं गातुम् इच्छन्ति चेत् गायन्तु पठन्तु श्लोकं पठितुम् इच्छन्ति श्लोकं पठन्तु शङ्काः अस्ति चेत् शङ्काः सन्ति चेत् पृच्छन्तु पाठः अभवत् शङ्का अस्ति पृच्छन्तु गीतं गायन्ति कवि कवि कवयः कविः कवि कवयः कविः इकारान्त पुल्लिङ्गशब्दः कविः कवि कवयः कवौ नास्ति आदौ पुनः हरिः